महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानदं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि नित्यम्। योगेन चित्तस्य पदेन वाचामलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तो भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसंग्रहः। इष्टिपसंख्यानवती शुद्धगणाविपृतगूढसूत्रार्थः व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् इष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। क्षम्यताम्। एवं च श्रूयते वा? आं महोदय श्रूयते। श्रूयते, अस्तु। एवं च न धातुलोप आर्धधातुके इति सूत्रं प्रसृतमासीत्, यत्र धातुलोपे इत्यत्र बहुव्रीहिसमासः अपेक्षितः, न तु षष्ठी तत्पुरुषसमासः इति अपि चर्चा तत्र कृता। धातुशब्देन तावत् धात्ववयवः अत्र विवक्षितः। कृत्स्नस्य धातोः लोपे सति तत्र गुणवृद्धिप्रसङ्गाभावात् व्यर्थं सूत्रं भवति। अतः अत्र धातुशब्देन धात्वेकदेशः गृह्यते, धात्ववयवः गृह्यते, न तु कृत्स्नो धातुः इति तत्र चर्चा प्रवृत्ता आसीत्। उदाहरणानि अपि दर्शितानि खलु। लोलुवः, पोपुवः, मरीमृजः इत्यादीनि तावत् उदाहरणानि प्रदर्शितानि शास्त्रकारेण। इदानीं यदि अस्मिन् सूत्रे धातुग्रहणं नास्ति चेत् लोपे आर्धधातुके इति एतावदेव अस्ति इति मन्यामहे। आर्धधातुके परे यदि लोपो भवति तर्हि आर्धधातुके परे ये गुणवृद्धिः प्राप्नुतः तेन भवतः इति एवं वदामश्चेत्, उदाहरणार्थम् अत्र किमर्थम् एवं पृच्छति इति चेत् आर्धधातुकम् इति संज्ञा प्रत्ययस्य कदा भवति? एकस्य प्रत्ययस्य आर्धधातुकम् इति संज्ञा कदा भवति इति चेत् यदा धातोः विहितं चेत् भवति, तदा एव तस्य आर्धधातुकम् इति संज्ञा भवति खलु। धातुविहितं यदि न स्यात्, धातोः विहितस्य एव प्रत्ययस्य आर्धधातुकम् इति संज्ञा भवति। अधातुविहितानां प्रत्ययानां धातुसंज्ञा इति नास्ति। उदाहरणार्थम् उपगोः अपत्यम् औपगवः इत्यत्र उपगुशब्दात् विधीयमानस्य अण् प्रत्ययस्य आर्धधातुकम् इति संज्ञा नास्ति। कुतः? धातोः विहितं नास्ति, प्रातिपदिकाद् विहितम् इति। प्रातिपदिकाद् विहितः अयं प्रत्ययः, अतः तस्य प्रत्ययस्य आर्धधातुकम् इति संज्ञा न भवति, धात्वधिकारविहितस्यैव। एवं च यदि आर्धधातुकम् इति पदम् अस्ति चेत् तर्हि आर्धधातुके परे लोपः इति एवं वदामश्चेत् तर्हि तस्य कस्य भवति लोपः? धातोरेव खलु भवति। इदानीं धातुविहितत्वात् आर्धधातुकसंज्ञा प्रत्ययस्य, इदानीम् आर्धधातुके परे लोपः इति चेत् इदानीं स लोपः कस्य भवति इति चेत् सम्बन्धिवाचकत्वात् धातोरेव भवति इति। धातुशब्दं विनापि धातुशब्दम् अत्र धातोः अर्थावगतिर्भवति, न लोपे आर्धधातुके इति एतावदेव कुर्वन्तु इति पृच्छकस्य आशयः। अवगतं वा? अवगतम्। आर्धधातुकपदमहिम्ना एव अत्र धातुः पूर्वमस्ति। आर्धधातुकं परे यदि चेत् तर्हि पूर्वं धातुरेव स्यात्। लोपे इति उच्यमाने धातोरेव लोपः भवति, किमर्थम् एवं सर्वम् इति मनसि निधाय पृच्छकः पृच्छति प्रश्नम्। इदानीं पश्यामः तर्हि किं किं भवति यदि तथा न भवति चेत्। कुत्र अस्ति?
यदि अस्मिन् सूत्रे धातुपदं नास्ति चेत् किं भवति, कुत्र दोषः भवति इति पश्यामः। दलकृत्यप्रयोजनानि। धातुग्रहणं किम्? किमर्थं धातु इति पदस्य ग्रहणं कुर्वन्ति? लोपे आर्धधातुके, न लोपे आर्धधातुके। लोपे सति आर्धधातुके परे लोपे सति गुणवृद्धिः न भवतः इति एतावदेव सूत्रमस्तु इति पृच्छकस्य आशयः। अत्र पश्यन्तु, उदाहरणं किं दत्तं? लविता, लूयि लविता। लोपे सति, लोपे जाते किं न भवति? आर्धधातुके परे गुणवृद्धिः न भवतः इति सूत्रार्थः स्यात्। अयमेव नियमः न भवति। आर्धधातुके परे धातोर्लोपः इति। इदानीं को अर्थः भवति इति चेत् धातुशब्दस्यैव लोपः अथवा धात्वयवस्यैव लोपः इति कश्चन नियमः न भवति। लोपे जाते, लोपे सति आर्धधातुकनिमित्तकाः, आर्धधातुकनिमित्ते ये गुणवृद्धिः प्राप्नुतः तेन भवतः इति एव सूत्रार्थः भवति। इदानीं लोपः आर्धधातुकनिमित्तो वा भवतु, अनार्धधातुकनिमित्तो वा भवतु, अनैमित्तिको वा भवतु, यत्किमपि वा भवतु, लोपे सति आर्धधातुकं प्रत्ययं निमित्तीकृत्य यदि गुणवृद्धिः प्राप्नुतः तर्हि तेन भवतः इति सूत्रार्थः सिद्ध्यति। पृच्छकः किम् अङ्गीकृतवान्? पृच्छकस्य आशयः कः आसीत्? आर्धधातुकम् इति पदं यदस्ति तत् सम्बन्धिवाचकमिव अस्ति। आर्धधातुकं तदा एव भवति यदि धातोः विहितं भवति। आर्धधातुकम् इति प्रत्ययस्य नाम कदा भवति इति चेत् यदा धातुविहितं भवति। तस्मिन् आर्धधातुके परे लोपः इति चेत् तर्हि तत् धातोरेव लोपः भवति। एवं धातोः एव लोपः विनापि धातुशब्देनापि अवगम्यते इति अङ्गीकृत्य पृच्छकः पृष्टवान् प्रश्नः। तस्य समाधानम् उच्यते, यदि धातोः इति पदं नास्ति चेत् केवलं लोपे न लोपे आर्धधातुके इति एतावदेव भवति, तर्हि आर्धधातुके परे आर्धधातुके इति शब्दस्य लोपविशेषणम् अपि भवितुं शक्यते, केवलस्य गुणवृद्धिविशेषणमपि कर्तुं शक्यते। यदि लोपो भवति तदा आर्धधातुकं निमित्तीकृत्य यदि गुणवृद्धिः प्राप्नुतः तर्हि ते गुणवृद्धिः न भवतः इति सूत्रार्थः अपि वर्णयितुं शक्यते स्म। तदा किं भवति? लोपे सति इदानीं लुञ् इति धातुः खलु, लुञ् छेदने इति धातुः। इदानीं लुञ् छेदने इत्यत्र यकारः योऽयं वर्तते, अन्तिमः चर्मवर्णः यकारः, तस्य यकारस्य धातुसंज्ञा प्रागेव लोपो भवति, उपदेशावस्थायामेव। उपदेशावस्थायामेव यकारस्य लोपो भवति। लुञ् इत्यस्य धातुसंज्ञा भवति, तदनन्तरं हलन्त्यम् इति लोपः नास्ति, पूर्वमेव हलन्त्यम् इति लोपः। अवशिष्टस्य लू इत्यस्यैव धातुसंज्ञा। अवगतं वा? अवगतम्। इदानीं धातुसंज्ञायाः प्रागेव लोपः जातः। इदानीं धातुसंज्ञा तु अनन्तरं भवति, लोपस्य अनन्तरम् इत्संज्ञापूर्वकं लोपः, तस्य अनन्तरं लू इत्यस्य क्रियावाचकस्य भूवादयो धातवः इति धातुसंज्ञा। तदनन्तरं नुल् त्रिचौ इति त्रिच् प्रत्ययः, त्रिच् प्रत्ययस्य इडागमः लू इट् त्रिच् इति अस्ति। इदानीम् आर्धधातुकस्य इड्वलादेः सार्वधातुक आर्धधातुकयोः इति सूत्रेण गुणस्य प्रसंगः। इदानीम् आर्धधातुकं प्रत्ययः इतृ इति, इट् आगमः त्रिच् प्रत्ययः इतृ इति आर्धधातुकं, तस्मिन् परे गुणस्य प्राप्तिः, आर्धधातुके परे गुणः। लोपः अस्ति वा अत्र? नास्ति। लोपः जातः, पूर्वमेव जातः। लोपे जाते, लोपे सति आर्धधातुकं निमित्तीकृत्य गुणवृद्धिः न भवतः इति भवति सूत्रार्थः। न लोपे आर्धधातुके इति एतावदेव सूत्रम्। न धातुलोपे आर्धधातुके इति नास्ति, न लोपे आर्धधातुके इति सूत्रम्।
किन्तु सः लोपः आर्धधातुकं निमित्ते न भवत्। सत्यं सत्यं सत्यम्। इदानीं सूत्रार्थः कः? लोपे जाते लोपो भवति। किं निमित्तीकृत्य लोपः? यत्किमपि वा निमित्तीकृत्य लोपः भवतु नाम। लोपः जातः चेत् अनन्तरं यदि आर्धधातुकं निमित्तीकृत्य गुणवृद्धिः भवतश्चेत् तेन भवतः इति सूत्रार्थः। इदानीं लोपः जातः वा इति चेत् पश्यन्तु, पूर्वं लूञ् इति अवस्थायामेव यकारस्य लोपः जातः। यकारस्य पञ्चम चवर्गपञ्चमस्य य इति वर्णस्य लोपः जातः। लोपे जाते इदानीम् आर्धधातुकं निमित्तीकृत्य गुणस्य प्राप्तिः। ईतृ इति विशिष्टस्य त्रिस्प्रत्ययं निमित्तीकृत्य अत्र लु इति ऊकारस्य गुणप्रसङ्गः। लोपे जाते आर्धधातुकं निमित्तीकृत्य यदि गुणवृद्धिः प्राप्नुतः ते न भवतः इति सूत्रार्थः भवति। दोषः भवति अत्र। लविता इति इष्टं लुईता इत्येव भवति, लुविता इति भवति, उवङ्गादेशः प्राप्नोति गुणाभावे। तद् मा भूत् इत्येवमर्थम् अत्र किं कृतं? न धातुलोपे आर्धधातुके इति सूत्रम्। न धातुलोपे इत्यस्य इदानीं को अर्थः? धात्वयवस्य लोपः स्यात्। इदानीं धात्वयवस्य लोपः नास्ति, यकारः। धातुसंज्ञायाः प्रागेव यकारस्य लोपः जातः। धातुसंज्ञा तु हलन्त्यम् इत्यस्य अनन्तरं प्रवृत्तम्। महोदय, तत्र औपदेशिक अवस्था एव धातुपाठे लुञ् इति एव वर्तते किल? सत्यं सत्यं सत्यं। तत्र धातुसंज्ञा कृता अस्ति वा? धातुपाठे विद्यमानानां धातुसंज्ञा कृता कदा भवति? अयं विशिष्टः अयं नाम धातुसंज्ञा धातुपाठः इति एकः पाठविशेषः, ग्रन्थविशेषः। तत्र भू एध स्पर्ध इति एवं सर्वेषां धातूनां तत्र एतेषां तत्र परिगणनं कृतं पट्टि वर्तते। तत्र विद्यमानानां शब्दानां चर्मवर्णस्य हलन्त्यम् इत्यादिना लोपः भवति। यद् अवशिष्टं भवति शब्दं तत्र तस्य क्रियावाचकत्वम् अस्ति इति कारणेन भूवादयो धातवः इति धातुसंज्ञा क्रियते अनन्तरं। धातुसंज्ञा प्राक् भवति, अनन्तरम् इत्संज्ञया लोपः इति नास्ति नियमः। इत्संज्ञा आदौ भवति, तदनन्तरं धातुसंज्ञा भवति। अवगतं वा? इदं तु अवगतं, किन्तु एकः प्रश्नः शङ्का मां बाधते। प्रथमं लोपम् अपि आर्धधातुकं निमित्तिकं नास्ति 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 अत्र नास्ति, किन्तु सूत्रस्य अर्थः अस्ति। सूत्रस्य अर्थः किम् एवं चिन्तितवान् प्रश्नकारः किं चिन्तितवान्? प्रश्नकारः किं चिन्तितवान्? आर्धधातुके परे लोपं विशेषयामः इति। आर्धधातुके परे लोपः इत्युक्ते तद् धातोरेव लोपः भवति इति चिन्तितवान्। समाधाता किं वदति? भवान् यदि आर्धधातुकं लोपविशेषणं करोति तर्हि आर्धधातुकं गुणस्य वृद्धेश्च विशेषकं न भवति, एकस्य विशेषणं भवितुं शक्यते। अहम् एवं करोमि, यदि भवता आर्धधातुकग्रहणस्य लोपविशेषणं कर्तुं शक्यते, अहं गुणवृद्धिविशेषं करिष्यामि, लोपविशेषणं न करिष्यामि इत्यपि समाधानं कृत्वा सः वदति आर्धधातुकग्रहणम् उभयविशेषणं तदा एव भवति यदा धातुपदस्यापि तत्र व्यवहारः भवति, बहुव्रीहिसमासः सिद्धो भवति। बहुव्रीहिसमासे सिद्धे जाते उभयविशेषणम् आर्धधातुकग्रहणं भवति, नो चेत् अन्यतरविशेषणं भवति। अथवा लोपं विशेषयितुं शक्यते अथवा गुणवृद्धिं विशेषयितुं शक्यते आर्धधातुकपदेन। बहुव्रीहिसमासः यावत्पर्यन्तं न सिद्ध्यति तावत्पर्यन्तम् आर्धधातुके इति पदस्य उभयविशेषणत्वं न सिद्ध्यति।
आम् लोप विशेषणमपि गुणवृद्धि विशेषणमपि एतदुभयं तदा एव सिद्ध्यति यदा धातुलोपे इति बहुव्रीहिसमासः भवति। यदि धातु इति पदमेव नास्ति, एकं लोपः इत्येव पदमस्ति, तदा समासः नास्ति, अन्यतरविशेषणं सिद्ध्यति, न तु उभयविशेषणम्। प्रश्नकारः लोपविशेषणं करिष्यामि इति चिन्तितवान्, विनापि धातुपदेन लोपविशेषणं करिष्यामि तेन इष्टसिद्धिर्भवति इति चिन्तितवान्, परन्तु तथा भवितुं न शक्यते इति उदाहरणं नाम तस्य प्रत्युदाहरणं यच्छति कृतिकारः। अवगतं वा? किञ्चित् अवगतं, चिन्तयामि तत्परं तत्परम सर्वम। हिंदी में बताना है? नहीं, हिंदी में नहीं, वो समझ गए। मैं आप क्या कहना चाह रहे हैं समझ गए, संस्कृत में समझ गए, पर इसमें हमको थोड़ा और सोचने की भी आवश्यकता है। जी, एक बार हिंदी में थोड़ा सा। ठीक है बता देते। अभी प्रश्न पूछने वाले ये सोच रहे थे कि आर्ध धातुकम ये जो पद है ये तो एक संबंधीवाचक पद है, यानी वो किसी विशेष का अपेक्षा रखता है। क्या है? जब तक वो धातु से विहित ना हो उन प्रत्ययों को हम आर्ध धातुक ये संज्ञा नहीं देते। तो आर्ध धातुक शब्द के श्रवण मात्र से हमें ये पता लग गया कि ये धातुओं से विहित है। तो अब आर्ध धातुक के परे रहते लोप ऐसा कहेंगे तो वो लोप किसका होगा? धातु का ही होगा, क्योंकि वो आर्ध धातु के शब्द ही मिलता है हमें जब वो धातु से विहित हो प्रत्यय। तो प्रश्न पूछने वाला ये सोच रहे थे कि यहाँ सूत्र में धातु शब्द की कोई जरूरत नहीं है, आवश्यकता नहीं है, केवल लोपे आर्ध धातु के न इति एतावदेव सूत्रम कुर्मः इति सः चिन्तितवान्। उसने ये सोचा कि हम आर्ध धातु के जो शब्द है इसको हम लोप का विशेषण कर देंगे। किसके परे रहते लोप? आर्ध धातु के परे रहते लोप। ये विशेषण कर देंगे, ऐसे उन्होंने सोच रहा था। परंतु जब धातु शब्द का पाठ नहीं करेंगे तब तक हमें बहुव्रीहि समास का लाभ नहीं होगा। धातु लोप ये जो पद है इसमें बहुव्रीहि समास का जब तक लाभ नहीं होगा तब तक जो है आर्ध धातुकम इस पद को हम दोनों के विशेषण, किन दोनों के? एक तो लोप का भी विशेषण, एक गुणवृद्धि का भी विशेषण करना था हमें। जिस आर्ध धातु के परे रहते धातु के अवयव का लोप हो, उसी आर्ध धातु के परे रहते यदि गुणवृद्धि भी प्राप्त हो रहे हों तो वो नहीं होंगे। तो ये सूत्र का अभीष्ट अर्थ है। हम चाहते हैं कि आर्ध धातुक जो पद है ये लोप का भी विशेषण बने और वो गुणवृद्धि का भी विशेषण बने। लोप भी आर्ध धातु के परे रहते हो और उसी आर्ध धातु के परे रहते गुणवृद्धि भी प्राप्त हो रहे, तो तभी ये सूत्र संचरित होगा। तो पूर्व प्रश्न पूछने वाला ये सोच रहे थे कि आर्ध धातु के शब्द की महिमा से हमें धातु का वहां पर बिना भी धातु से हम धातु का ये अर्थ जो है अर्थापत्ति से कर सकते थे। परंतु अर्थापत्ति से वो तो कर सकते थे, परंतु आप गुणवृद्धि का विशेषण नहीं बना सकते थे आर्ध धातु को। या तो आप धातु से संबंधित कर दे, जैसे लोप के साथ संबंध करने से धातु आर्ध धातु के परे रहते लोप, वो लोप किसका होगा? वो धातु का होगा। इतना ही लाभ हो सकता है, परंतु आर्ध धातु का आप गुणवृद्धि के साथ विशेषण नहीं जोड़ सकते। ये तभी प्राप्त होगा जब हम बहुव्रीहि समास करेंगे। बहुव्रीहि समास करने के लिए आपको एक और पद की जरूरत है। एक पद को हम समास नहीं कर सकते, दो पद अगर मिलेंगे तो ही समास बनेगा। हाँ, तो इस कारण धातु का लोप होना चाहिए। धातोरवयवस्य लोपः यस्मिन् आर्ध धातुके तस्मिन्नेव आर्ध धातुके यदि गुणवृद्धिः अपि प्राप्नुतः तर्हि तेन भवतः इति सूत्रार्थः तदा एव सिद्ध्यति यदा अत्र धातुपदम् अस्ति। इतोपि विशेषणं करिष्यामि। अत्र इदानीं लोपे जाते उस समस्या का समाधान देने वाले ये बता रहे थे, अगर यहाँ पर धातु शब्द नहीं होगा, केवल लोप इतना ही होगा, तो लोप होने पर आर्ध धातु का आश्रय जो गुण और वृद्धि है वो नहीं होंगे। कितना ही सूत्रार्थ हो सकता है। लोप के हो जाने पर जो आर्ध धातु को निमित्त मानकर जो गुण और वृद्धि प्राप्त हो रहे थे वो नहीं होंगे। इतना सूत्रार्थ, ये सूत्रार्थ भी हो सकता है। जैसे आपने
ये सोचा कि आर्धातुक शब्द के महिमा से धातु का आक्षेप कर देंगे, अर्थापत्ति से धातु यहाँ है ऐसे समझ लेंगे। तो ये प्रश्न पूछने वाले का आशय था। तो समाधान देने वाले समाधाता ये कहते हैं कि आपको सदा ही धातु का ही उपन्यास हो, ये इसकी जरूरत नहीं है। लोप हो जाने पर आर्धधातुक को निमित्त मानकर जो गुणवृद्धि प्राप्त हो रहे थे वो नहीं होंगे, ये भी तो सूत्रार्थ हो सकता है। लोप हो जाने पर यहाँ हो गया लोप, लुई धातु के जो यकार है वो धातु संज्ञा को प्राप्त होने से पूर्व ही यकार का अनुबंध लोप हो गया। उसके बाद अनुबंध के लोप होने के बाद, अनुबंध कहते हैं इत संज्ञा को, इत संज्ञा और उसका जो लोप है उसको अनुबंध कार्य कहते हैं। तो अनुबंध कार्य हो जाने पर यहाँ लू जो बचा था, उस बचे हुए जो लू है उसको हमने धातु ये संज्ञा दी हमने, भूवादयो धातवः इस सूत्र से। तो धातु ये संज्ञा प्राप्त होने से पहले ही लोप हो चुका है। तो लोप के हो जाने पर आर्धधातु के परे रहते जो गुण वृद्धि होंगे वो नहीं होंगे। यहाँ धातु का आक्षेप भी कर लीजिए आप, धातु को गुण वृद्धि नहीं होंगे, तो ये धातु है तो उसको गुण वृद्धि नहीं होंगे, यहाँ दोष होने लग जाएगा। तो इस कारण तो उन्होंने कहा कि अत्र धातु पदस्य अपेक्षा अस्ति, नो चेत दोषः भवति। धातोरेव अवयवस्य लोपः आर्धधातुके परे स्यात्, तस्मिन्नेव च आर्धधातुके गुणवृद्ध्योरपि प्राप्तिः स्यात्, तदा एव अस्य सूत्रस्य प्रवृत्तिर्भवति। नो चेत् लुञ् लविता इत्यत्रापि स्यात् दोषः। अवगतं वा? अवगतं वा? अवगतम्। इदानीं तस्यैव किञ्चित् विवरणं मया दत्तं। लुञ् लवने इति धातोः हलन्त्यम् इति इत्संज्ञायां लोपः प्रागेव धातु संज्ञायां सर्वविधिभ्यो लोपविधिः बलीयान् इति लोपे कृते पश्चात् लू इत्यस्य धातु संज्ञायां संज्ञा इति, क्षम्यतां दोषः जातः, संज्ञा इति यकारलोपः धातुलोपः नैव भवति इति प्रत्युदाहरणं भवति। धातुलोपः नास्ति इदं यकारः, लुञ् इत्यत्र योऽयं यकारः वर्तते धातुसंज्ञायाः प्रागेव भवति लोपः। अतः लोपे जाते धातोः गुणवृद्धिः न भवतः इति सूत्रार्थः स्यात्। आर्धधातुके परे लोपे जाते आर्धधातुकं निमित्तीकृत्य ये गुणवृद्धिः धातोः भवतः तेन भवतः इति सूत्रार्थः स्यात्। आक्षेपः भवतु नाम आर्धधातुकपदमहिम्ना धातोः आक्षेपः भवतु नाम लोपे जाते इति भवति चेत् लोपे जाते अस्ति लोपः, यकारस्य लोपः, धातुः अपि वर्तते लू इति, तस्य आर्धधातुकं निमित्तीकृत्य अथवा आर्धधातुकम् आश्रित्य गुणवृद्धिः प्राप्तिर्न भवति, गुणवृद्ध्योः प्राप्तिर्न भवति इति कृत्वा निषेधः जायते। लविता इति रूपं न सिद्ध्यति, अत्र इष्यते गुणस्य प्राप्तिः, तत् न भवति। अवगतं वा? इदानीं द्वितीयम् उदाहरणं प्रदर्शयन्ति। रेडसि इति, रेट् असि इति रूपं, रेट् असि रेडसि, रेडसि इति कोऽयं रेड्? रेड् इति एकं पदं, ऋष ऋष हिंसायाम् इति धातुः, ऋष इति एकः धातुः, ऋष इत्यपि एकः धातुः, ऋष ऋष हिंसा, ऋष ऋष हिंसायाम् इति धातुः। इदानीं ऋष इति धातोः विच् इति प्रत्ययः अन्येभ्योऽपि दृश्यन्ते इति सूत्रम्। कुत्र अस्ति इदं सूत्रम्? अन्येभ्योऽपि दृश्यन्ते, बहुत्र अस्ति। अन्येभ्योऽपि दृश्यते, अन्येष्वपि दृश्यते, अन्येभ्योऽपि दृश्यन्ते इति तृतीयाध्यायस्य द्वितीये पादे सूत्रत्रयं विद्यते। द्वितीयाध्यायस्य तृतीयाध्यायस्य द्वितीये पञ्चसप्तमितमं सूत्रम् एकम्, अपरं तु शतोत्तर षट्सप्ततितमं सूत्रं, तृतीयं तु शतोत्तर 30तमं सूत्रम्।
तत्र अन्येभ्योऽपि दृश्यन्ते इति कुत्र अस्ति? विच् प्रत्ययः कुत्र विद्येते? विच् प्रत्ययः विजुपेत् छन्दसि 25तमं सूत्रम् अन्येभ्योऽपि दृश्यन्ते। लब्धं वा? विजुपेत् छन्दसि इति सूत्रात् विच् इति अनुवर्तते। लब्धं वा? पश्यन्तु सर्वे। 3 to 75 आतो मनिन् क्वनिब् वनिपश्च अन्येभ्योऽपि दृश्यन्ते। विच् छन्दसि, छन्दसि विच् इति प्रत्ययः भवति। आतो मनिन् क्वनिब् वनिपः च भवन्ति, अन्येभ्यः अपि दृश्यन्ते छन्दसि। अन्येभ्योऽपि धातुभ्यः एते प्रत्ययाः विच् प्रत्ययः मनिन् क्वनिब् वनिप् प्रत्ययाश्च दृश्यन्ते इति सूत्रार्थः। इदानीं छन्दसि विषये, छन्दसि नाम वेदे ऋषधातोरपि विच् प्रत्ययः दृश्यते। लोके तथा नास्ति, लोके प्रयोक्तुं न शक्यते। अन्येभ्योऽपि दृश्यन्ते छन्दसि भवति। एवं रेट् इति पदं ऋषधातोः विच् प्रत्ययः क्रियते। विच् प्रत्ययस्य वु वकारः अवशिष्यते, तस्य वकारस्यापि वेरप्रक्तस्य इति लोपः जायते। जातो वा लोपः? लोपे जाते। इदानीं कस्य लोपः जातः? प्रत्ययस्य एव लोपः जातः। प्रत्ययलोपे जाते तमेव प्रत्ययं प्रत्ययलक्षणेन पुनः प्रत्ययलोपे प्रत्ययलक्षणम् इत्यङ्गीकृत्य किं क्रियते? ऋष इति धातोः उपधायाः इकारस्य गुणः क्रियते। प्रत्ययं निमित्तीकृत्य पुनः उपधायाः स्थाने गुणस्य प्रसक्तिः। इदानीं लोपे जाते लोपः कस्य इति किमपि नास्ति। लोपे जाते धातोः गुणो न भवति इति सूत्रार्थः। लोपे जाते आर्धधातुकं निमित्तीकृत्य धातोः गुणो न भवति इति सूत्रार्थः। लोपः जातः वा? जातः। कस्य? पकारस्य वा? प्रत्ययस्यैव। प्रत्ययस्यैव लोपः जातः। तस्मिन् प्रत्यये परे आर्धधातुकमेव तत् आर्धधातुकस्यैव प्रत्ययस्यैव लोपे जाते तस्मिन्नेव परे प्रत्ययलक्षणेन किं न भवति? धातोः स्थाने गुणवृद्धिः न भवतः। धातोरवयवस्य गुणो न भवतः, वृद्धिश्च न भवतः इति कृत्वा ऋष इति इकारस्य एकारादेशः नैव स्यात्, दोषः भवति। अतः धातुः इति पदस्य अपेक्षा वर्तते। यदि धातुः इति नास्ति चेत् अत्र दोषः भवति। अवगतं वा? विच् प्रत्ययस्य अर्थः किमर्थम् उपयुज्यते? विच् प्रत्ययस्य अर्थो वा? यदि रेड् शब्दः अस्ति तर्हि अर्थः किम् अस्ति अत्र? रेड् हिंसकः इत्येव अर्थः। हिंसां करोति इति रेट्। कर्ता एव अर्थः। कर्तरीकृत्। रेडसि, सः रेडसि इत्यस्य को अर्थः? सः हिंसको अस्ति इत्यर्थः। त्वं हिंसकः अस्ति। त्वं हिंसकः असि। सः अस्ति, रेड् अस्ति, सः त्वं रेडसि। रेडसि इति चेत् त्वं हिंसकोऽसि इत्यर्थः। एवं च रेड् इति पदं तद् अनन्तरं सुपुत्पत्तिर्भवति, हलङ्यादिलोपः भवति, झलांनिषोन्ते इति सर्वं प्रक्रिया रेट् रेड् इति उभयम्। एवं च अत्र उदाहरणं किमस्ति इति चेत् वेरप्रक्तस्य इति सूत्रेण वकारस्यैव लोपः जातः, प्रत्ययस्यैव लोपः, तस्मिन् लोपे जाते आर्धधातुकं निमित्तीकृत्य धातोः गुणवृद्धिः न भवतः इति सूत्रार्थः स्यात्। इदानीं धातुलोपे इति पदं यदि भवति तर्हि उभयविशेषणम्। आर्धधातुकं निमित्तीकृत्य धातोरवयवस्य लोपः स्यात्, न तु प्रत्ययस्य इति सूत्रार्थः स्फुटः भवति। महोदय किञ्चित् वक्तुम् इच्छामि। इदम् उदाहरणम् अवगच्छामि
किन्तु मन्ये काशिकायाम् अपि इदम् उदाहरणम् अस्ति, किन्तु मन्ये इदम् उदाहरणं सूत्रस्य अतिदूरम् अस्ति। सूत्रस्य दूरं वा? कुतः? अत्र मन्ये किन्तु आर्धधातुकं प्रवृत्तिम् इति नास्ति एव। नाम एवम् अस्ति, आर्धधातुकम् इति पदम् अस्ति, तद् धातुम् उपस्थापयति। पृच्छकः किम् अङ्गीकृतवान्? आर्धधातुकम् इति पदमहिम्ना अत्र धातोरुपस्थितिः विनापि शब्देनापि भवति इति कृत्वा धातुग्रहणं मास्तु इति चिन्तितवान् सः पृच्छकः। तत् बोधामि, किन्तु अस्मिन् अस्यां सिद्ध्याम् अस्मिन् प्रसंगे अस्य सूत्रस्य सन्तारेव नास्ति इति वा? न, पश्यन्तु, सूत्रे धातुपदं नास्ति, न लोपे आर्धधातुके इत्येव सूत्रम्। इदानीं लोपः जातः वा न वा? ये बोधामि, क्योंकि मेरे को ये कि कोई सोचेगा ही नहीं, मतलब इतना दूर है ये सिद्धि और ये सूत्र कि दोनों को मिलाने का कोई नहीं सोचेगा, मतलब इसमें संशय अपि नास्ति। अस्ति नु अत्र गुणनिषेधः से कृते यदि लोपः केवलं शब्दः अस्ति तर्हि अत्र तस्य प्रसक्तिः अस्ति सूत्रस्य। अस्ति आर्धधातु के परे रहते गुण वृद्धि हो रहे हैं, और लोप का प्रसंग है क्या, यहाँ पर लोप हुआ है क्या, इतना ही देखेगा। लोपे जाते कस्य लोपः इति विशेषणं किमपि नास्ति अत्र। आर्धधातुकस्य वा लोपः, प्रत्ययस्य लोपो वा, धातोर्लोपो वा, उपसर्गस्य लोपो वा, कस्य लोपः इति कश्चन किमपि विशेषणं नास्ति। लोपे जाते आर्धधातुकं निमित्तीकृत्य धातोः गुणवृद्धिः न भवतः इति सूत्रार्थः स्यात्। हमने आर्धधातुक इस पद के महिमा से हम धातु को ये ला सकते हैं, धातु का आक्षेप हो सकता है, परंतु वो धातु जो है वो गुणवृद्धि के प्राप्ति स्थान हो जाएंगे, गुणवृद्धि के आश्रय होंगे। तो आर्धधातु के परे रहते जो धातु हैं तो उसको गुणवृद्धि नहीं होंगे जब लोप हो जाए। इतना सूत्रार्थ हो सकता था। पर उसमें ये it would be a wonderful example if that lope of verb was due to आर्धधातुक, then it will be a great example. आप जैसे उदाहरणों में देखेंगे ना, लोल वहा पोप वहा इत्यादियों में, तो वहां सब कुछ ही घट रहा है। वहां आर्धधातुकं निमित्तीकृत्येव लोपः, आर्धधातुकं निमित्तीकृत्येव तत्र गुणवृद्धेः अपि प्राप्तिः, तत्र तु सुतरां संगच्छते सूत्रार्थः। अत्र यदि धातुपदं नास्ति चेत् तथापि साधयितुम् इच्छति सः पृच्छकः। लोलुवः पोपुवः इत्यत्र विनापि धातुपदं तत्र इष्टसिद्धिर्भवति इति तस्य आशयः भवति तत्र, परन्तु अन्यत्र दोषः भवति इति तत्तु सिद्ध्यति। लोलुवः पोपुवः इति सिद्ध्यति यदि पश्यन्ति तर्हि भवन्तः, तर्हि लोलुवः पोपुवः इत्यत्र आर्धधातुकं पदमस्ति, धातोरवयवस्य लोपः एव जायते अत्र, न तु अन्यस्य कस्यापि। धातोरेव लोपः जायते, लोपः जातः, धातोरेव गुणवृद्धिप्रसङ्गः, आर्धधातुकमेव परमस्ति, सर्वं सिद्ध्यति अत्र। लोलुवः पोपुवः सर्वं सिद्ध्यति। तत् केवलम् इष्टसिद्धिः एव प्रयोजनं न भवति, अनिष्टवारणम् अपि सूत्रस्य कार्यं भवति। अनिष्टवारणं अत्र इष्टं नास्ति। किं नास्ति इष्टम्? अत्र ललिता इत्यत्र गुणस्य निषेधः इष्टं नास्ति, अत्र गुणस्य प्राप्तिः इष्टा वर्तते, गुणस्य निषेधः नेच्छते अत्र। तर्हि तत्रापि दोषः भवति, अधिकप्रसङ्गित्वं सूत्रस्य भवति, अतिव्याप्तिदोषः। केवलं लोपः इति भवति चेत् तर्हि कस्यापि विशेषणं कर्तुं शक्यते, तर्हि दोषः भवति, अधिकप्रसङ्गित्वं सूत्रस्य भवति। अतिव्याप्तिदोषवारणार्थं एवं धातुपदम् अपेक्षितम्। धन्यवादः। मया तथापि किञ्चित् चिन्तनीयं। यतो हि काशिकायां प्रवृत्त्याम् उदाहरणानि सटीकानि भवन्ति।
सत्यं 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 उदाहरणानि बोधित्वा सर्वं विदित्वं भवति। सत्यं सत्यम्। अतः अत्र अस्य ग्रन्थस्य इयं महिमा वर्तते यत् उदाहरणमेव नास्ति अपि तु प्रत्युदाहरणानि अपि प्रदर्शयति। किमर्थम् इति चेत् अतिव्याप्तिः कुत्र भवति, अव्याप्तिः कुत्र भवति, तत्र एतत् उभयं प्रदर्श्यते। अत्र दलकृत्यप्रयोजनस्य इदमेव प्रयोजनं, काशिकाग्रन्थस्य अध्ययनस्य इदमेव मुख्यं प्रयोजनं यत् अतिव्याप्ति अव्याप्तिदोषाः ये सन्ति शास्त्रे तत् उभयं प्रदर्श्यते। अत्र बहुत्र तथा नास्ति, बहुषु ग्रन्थेषु तत्र एवं दलकृत्यप्रयोजनानि न प्रदर्श्यन्ते। किमर्थम् अत्र अस्य शब्दस्य किं प्रयोजनम्, अस्य शब्दस्य अभावे को वा दोषः स्यात् इत्यादि कौमुदी मध्ये वा अन्यत्र कुत्रापि प्रक्रियाकौमुदी मध्ये वा अथवा सिद्धान्तकौमुदी मध्ये वा एवं प्रदर्शनं न भवति अस्य ग्रन्थस्य। अतः लोके अस्य प्राधान्यं वैशिष्ट्यं सर्वत्र अङ्गीकारश्च वर्तते। दोषाः सन्ति सिद्धान्तेषु क्वचित्, परन्तु सर्वथा निराकर्तुं न शक्यते। काशिकाग्रन्थः अत्यन्तं प्राचीनः बहुदोषयुक्तः इति न वक्तुं शक्यते, अस्य महिमा अपि वर्तते। धन्यवादः। भवता इदानीं मम चिन्तनम् आरब्धं, मया चिन्तनीयं। न सन्तुष्टो अस्मि इदानीं, चिन्तनं करिष्यामि। अवश्यं कुर्वन्तु, अवश्यं कुर्वन्तु। इदानीं पर्णं न वेः इति अपरम् उदाहरणं। पर्णं न वेः, अत्र वेः इति उदाहरणं। वेदस्य एकं वाक्यं पर्णं न वेः इति। तत्र वेः इति उदाहरणं। तत्र वी गतिप्राप्ति गति व्याप्ति प्रजन कान्ति असन खादन इति धातोरर्थः, इति अर्थः वि इति धातोः। गतिः व्याप्तिः प्रजनं कान्तिः असनं खादनम् इति च। एवं च वि इति धातोः पुनः एवमेव विच् प्रत्ययः जायते। विच् प्रत्यये सति तस्य सर्वापहारी लोपः भवति। तस्मिन् परे वि इति ईकारस्य गुणप्रसङ्गः भवति। लोपः जातः आर्धधातुकनिमित्ते कृते यदि गुणवृद्धिः भवतः तर्हि ते न भवतः इति सूत्रार्थे कृते अत्रापि गुणनिषेधः स्यात्। तं वारयितुम् अत्र धातुपदम् उपन्यस्यति सूत्रकारः। पूर्वदेव अत्रापि पूर्वत् प्रत्ययस्य लोपः न तु धातुलोपः। अतः अत्रापि वेच् आगच्छति वा? स एव प्रत्ययः, विच् प्रत्ययः अन्येभ्यः दृश्यन्ते। स एव तत्र या प्रक्रिया आसीत् सा एव प्रक्रिया, रेट् इत्यत्र या प्रक्रिया आसीत् सा एव प्रक्रिया वेः इत्यत्रापि। वि शब्दस्य प्रथमाविभक्तौ एकवचनं वेः। अस्तु वा? वृत्तिं पश्यन्तु। अनुबन्धप्रत्ययलोपे मा भूत्। धातुग्रहणं किमर्थं क्रियते इति चेत् अनुबन्धलोपे सति अथवा प्रत्ययलोपे सति इदं सूत्रं न प्रवृत्तं स्यात्। अनुबन्धप्रत्ययलोपे मा भूत् प्रतिषेधः इति। ऋषेः हिंसार्थस्य विच् प्रत्ययलोपे उदाहरणं रेट् इति। ऋषेः ऋषधातोः हिंसार्थकस्य ऋषेः विच् प्रत्ययः भवति। तस्मिन् प्रत्यये परे इदम् उदाहरणं रेट् इति प्रत्ययस्य उदाहरणं। रेट् इति ऋषधातोः विच् प्रत्यये उदाहरणं रेट्। अवगतं वा? अवगतम्। एवं च धातुपदम् अपेक्षितं। लोपस्य उपरि आक्षेपः न क्रियते। सर्वथा लोपः इष्ट एव, तस्य उपरि आक्षेपः नास्ति। धातोः आर्धधातुके न गुणवृद्धिः इति चेत् सर्वथा दोषः भवति। अतः लोपस्य उपरि शङ्का नास्ति। इदानीं वृत्तौ नाम सूत्रे यदि आर्धधातुकम् इति पदं नास्ति चेत् तर्हि किं भवति? आर्धधातुके इति किम् इति पृच्छति। धातुलोपे सति ये गुणवृद्धिः प्राप्नुतः ते न भवतः इति सूत्रार्थश्चेत् वर्ण्यते। आर्धधातुकम् इति पदमेव नास्ति तर्हि किं भवति? कुत्र अतिव्याप्तिर्भवति इति चेत् सार्वधातुके परे अपि गुणवृद्धिर्निषेधः भवति। धातोरवयवस्य लोपे जाते सार्वधातुके परे अपि धातुलोपे जाते गुणवृद्धिः न भवतः इति सूत्रार्थः स्यात्।
खलु? आम्। अतः उच्यते आर्धातुके इति किं त्रिधाबद्धो ऋषभो रोरवीति इति उदाहरणं। सार्वधातुके माभूत् इति। रोरवीति कथं सिद्ध्यति पश्यन्तु। रोरवीति इति यङ्लुगन्तस्य रू-शब्दे इति धातोः यङ्लुगन्तस्य इदं रूपं रोरवीति इति। यङ्लुगन्तस्य लट्लकारस्य प्रथमपुरुषस्य एकवचनस्य रूपमिदं। रोरवीति, रोरोति, रोर्तः, रोरुवति इति रूपं चलति तस्य। रोरवी इति कथं भवति? रोरु इति धातुः। रोरु किं किं जातं? रु इति धातोः यङ् प्रत्ययः जातः। कृपया लिखन्तु। रु इति धातोः, रु शब्दे इति धातोः यङ् प्रत्ययः जातः। तस्य यङ् इति प्रत्ययस्य अथवा यङन्तस्य द्विर्वचनं जायते। सन्यङ्गोः इति द्विर्वचनं। रूय रूय इति द्विर्वचनं। तदनन्तरं हलादिशेषः इति रु रूय इति। तस्य यकारस्य लोपः जायते सन्यङ्गोः इति लुक्। सोरि यङोचिच इति लुक्। सन्यङ्गोः इति न। सन्यङ्गो इति द्विर्वचनं, यङोचिच इति लोपः। तस्य लुक् क्षम्यतां लुक् लोपः लुक्। यङोचिच इति लुक्। यङोचिच इति सूत्रं ह्यः दृष्टं। यङ् इति शब्दस्य यङ् प्रत्ययस्य यङः लुक् भवति कदा? अच् प्रत्यये परे अथवा न किमपि परे। परे किमपि न स्यात् तथापि लोपः भवति। अनैमित्तिको लोपः। निमित्तं विना अपि लोपः जायते। यत्किमपि निमित्तं स्यात् इति नास्ति अपेक्षा। विनापि निमित्तं यङ् प्रत्ययस्य लोपः भवति अथवा लुक् भवति। अत्र निमित्तं किमपि नास्ति, अतः लुक् जायते। यङोचिच इति यङो लुक्। रोरु। तदनन्तरं रूरु इति दुर्वचनम् आसीत् खलु? रूरु इति दुर्वचनम्। अस्य उकारस्य अभ्यासे विद्यमानस्य उकारस्य गुणो यङ्लुकोः इति सूत्रेण गुणः भवति। यङि यङ्लुकि च परे अभ्यासस्य गुणो भवति। आदिमस्य उकारस्य गुणः रोरु इति धातु। सनाद्यन्ता धातवः रोरु इति धातु। अवगतं वा? अवगतम्। इदानीं पश्यन्तु। रोरु अनन्तरं लट्लकारः। रोरु इति धातोः लट्लकारः प्रयुज्यते। लट्लकारस्य स्थाने किं किं भवति? रोरु तिप् मध्ये शप्। रोरु तिप् अन्यत् मध्ये कर्तरि शप् इति शप् प्रत्ययः। इदानीं धातुपाठे अष्टाध्यायी मध्ये नास्ति। धातुपाठे अदादिगणः इति एकः गणो वर्तते। श्रुतं स्यात् भवद्भिः। तत्र अदादिगणे एकं सूत्रं वर्तते। सूत्रं किमस्ति इति चेत् चर्करीतं च इति सूत्रम्। चर्करीतं च इति एकं सूत्रं वर्तते। चर्करीतं च इत्यस्य को अर्थः इति चेत् चर्करीतम् इति यङ्लुगन्तस्य पूर्वाचार्याणां संज्ञा। पूर्वाचार्याः ये आसन्, व्याकरणस्य ये विद्वज्जनाः ये आसन् पूर्वाचार्याः, ते यङ्लुगन्तं चर्करीतम् इति संज्ञया व्यवहरन्ति स्म। चर्करीतम् इति। चर्करीतं परस्मैपदं भवति इति तत्र सूत्रार्थः अदादिगणे पठितः। अयं योगः अदादिगणे इदं सूत्रं वर्तते चर्करीतं च इति। चर्करीतं च इति सूत्रम् अदादिगणे पठितं। कुत्र इति चेत् परस्मैपदप्रकरणे। एते धातवः परस्मैपदिनः इति उच्यते। तत्र परस्मैपदगणे चर्करीतम् इति पठितं सूत्रम्। यदि भवतां पार्श्वे धातुपाठः विद्यते चेत् कृपया अवलोकयन्तु यदा समयः प्राप्यते तदा। अस्ति चेत् इदानीं पश्यन्तु, नो चेत् अन्यदा पश्यन्तु। अदादिगणे वा महोदय? अदादिगणे अस्ति। अदादिगणे अस्ति। अन्ते अस्ति। अन्ते, आदौ नास्ति, अन्ते अस्ति। अदादिगणः अत्यन्तं लघुगणः। तत्र चर्करीतम् इति सूत्रं स्यात्। लब्धं वा? चर्करीत 73 या
17 चर्करीतं च इति सूत्रम्। चर्करीतं च तत्र अदादिगणे पठितम् इदं सूत्रम् इत्यस्य को अर्थः? चर्करीतं यदस्ति तत् अदादिगणकार्यं लभते परस्मैपदं च इत्यर्थः। अवगतं वा? अदादिगणपाठेन अदादिगणे पठितत्वात् यङ्लुगन्तं यदस्ति तत् अदादिगणकार्यं लभते परस्मैपदं च लभते इत्यर्थः। अथ त्रयः परस्मैभाषः तस्मात् परस्मैभाषः इति उक्तं। परस्मैपदमध्ये पठितत्वात् यङन्तः कथमस्ति? यङ् प्रत्ययः ङिद् अस्ति खलु? यङ् प्रत्ययः ङिद् अस्ति। ङित्वात् आत्मनेपदं लभते। अनुदात्तङित आत्मनेपदम् इति। ङित्वात् आत्मनेपदस्य प्राप्तिरासीत्। यङ् लुगन्तं यदस्ति तत् परस्मैपदं लभते। कथम् इति चेत् चर्करीतं च परस्मैभाषः इति। अवगतं वा? एवं च चर्करीतं यद् यङ्लुगन्तम् अस्ति यङ्लुगन्तस्य चर्करीतम् इति संज्ञा। चर्करीतं यदस्ति अथवा यङ्लुगन्तं यदस्ति तत् परस्मैपदं लभते एवम् अदादिगणकार्यं च लभते। अदादिगणकार्यं किं? शपः लुक् अधिप्रभृतिभ्यः शपः इति शपो लुक् खलु? द्वितीयगणे किं भवति कार्यं? शपः लुक् भवति अधिप्रभृतिभ्यः शपः इति सूत्रेण। एवं च रोरु शप् तिप् इति अस्ति। तिप् किमर्थमस्ति इति चेत् परस्मैभाषः इति उक्तत्वात्। चर्करीतं परस्मैभाषः इति उक्तत्वात् परस्मैपदम् अदादिगणे पठितम् इति कारणेन इदानीं शपः लुक् च भवति अधिप्रभृतिभ्यः शपः इति। तो किम् अवशिष्यते? रोरु प्लस् तिप् इति वर्तते। रोरु तिप् इति वर्तते। किमस्ति वा स्थितिः? इदानीं यङो वा इति एकं सूत्रं वर्तते। यङो वा कुत्र अस्ति? यङो वा सप्तमाध्यायस्य तृतीये पादे वर्तते इदं सूत्रं 7.3। यङो वा इति ब्रुव ईट् यङो वा इति सूत्रं। सार्वधातुकार्धधातुकयोः इति सूत्रं श्रुतं स्यात् भवद्भिः। 80-85 मध्ये किमपि अस्ति सार्वधातुकार्धधातुकयोः इति सूत्रम्। 84 प्रकरणे तस्य अनन्तरमेव पश्यन्तु। तत्र यङो वा इति सूत्रं भवति। 94 यङो। लब्धं वा? तत्र पूर्वमस्ति किं? ब्रुव ईट् इति सूत्रम्। ब्रुव ईट् इति सूत्रम्। तस्मादपि किञ्चित् पूर्वं गच्छन्तु। तत्र नाभ्यस्तस्याचि पिति सार्वधातुके इति सूत्रम्। तत्र पिति सार्वधातुके इति अनुवर्तते। पिति सार्वधातुके इति अनुवर्तते। पिति सार्वधातुके ब्रुव यङुः वा ईडागमो भवति। सर्वम् अनुवर्तयन्तु अत्र। अत्र मध्ये हलि इत्यपि वर्तते। कुत्र? उतो वृद्धिर्लुकि हलि इति। 89 तत् हलि इति पदमपि योजयन्तु। हलि पिति सार्वधातुके ईडागमो भवति। कस्मादुत्तरस्य इति चेत् यङः उत्तरस्य। यङः उत्तरस्य पित् सार्वधातुकं कुत्रापि न लभ्यते। कुतः इति चेत् यङ् प्रत्ययः ङिद् अस्ति इति कारणेन सर्वथा तत्र तिङ् षित् सार्वधातुकम् अथवा तिङ् प्रत्ययः स्यात् षित् प्रत्ययो वा स्यात् उभयं न लभ्यते। सर्वथा आत्मनेपदं भवति। अतः अत्र यङ् इति पदेन यङ् लुक् विवक्षितम्। यङः इति पदेन अत्र यङ् लुक् विवक्षितं वर्तते। यङ्लुगन्ताद् उत्तरस्य पित्सार्वधातुकस्य हलादि पित्सार्वधातुकस्य ईडागमो भवति इति सूत्रार्थः यङो वा इति सूत्रस्य। यङ् अस्ति वा? रोरु रोरु इति यङन्तमस्ति वा? यङ्लुगन्तमस्ति वा? आम् अस्ति। तस्य उत्तरस्य तस्मादुत्तरस्य
पित् सार्वधातुकं हलादि वर्तते वा? तिप् आम् तिप् इति पित् सार्वधातुकमस्ति। पित् अपि अस्ति, हलादिरपि अस्ति, सार्वधातुकमस्ति। सार्वधातुकमपि अस्ति। तस्य ईडागमः भवति। किं भवति? रोरु ईट् तिप् इति भवति। रोरु ईट् तिप् इति भवति। शपः लुक् जायते, रोरु ईति। इदानीम् आर्धधातुके परे लोपः इति नास्ति। धातोरवयवस्य लोपः चेत् भवति गुणवृद्धेन भवतः इति सूत्रार्थः। धातोरवयवस्य लोपो भवति चेत् तत्र धातोः गुणवृद्धेन भवतः इति सूत्रार्थः चेत् तर्हि सार्वधातुके परे अपि पुनः अत्र रोरु इत्यत्र ऊकारस्य द्वितीयस्य ऊकारस्य गुणः भवति। रोरु इति सार्वधातुक आर्धधातुकयोः रोरो इति रोरव इति रोरवीति इति रूपम्। अत्र यदि आर्धधातुके परे इति सूत्रे नास्ति, न धातुलोपे गुणवृद्धेन इति सूत्रार्थः, धातुलोपे जाते गुणवृद्धेन भवतः इति सूत्रार्थः चेत् वर्ण्यते, तर्हि धातुलोपः जातः। अत्र यङ् प्रत्ययस्य लोपः जातः, धातुलोपे जाते गुणवृद्धेन भवतः इति कृत्वा सार्वधातुकाश्रयस्यापि गुणस्य निषेधः स्यात्। आर्धधातुके इति पदमहिम्ना अत्र न भवति। नो चेत् इदं सूत्रं तत्रापि प्रसक्तं स्यात्। रोरवीति इत्यत्रापि गुणं निषेधयति, अतिप्रसङ्गं वारयति। इदानीम् आर्धधातुके इति पदमहिम्ना केवले आर्धधातुके एव अस्य सूत्रस्य प्रवृत्तिः, सार्वधातुकाश्रये गुणे तावत् अस्य सूत्रस्य नैव प्रसक्तिः इति अधिकप्रसङ्गित्वं वारयति। अवगतं वा? महोदय, पक्षे रोरोति इति भवति वा? पक्षे रोरोति, रोरवीति रोरोति, रोरुतः रोरुवति इति रूपम्। रोरवीति रोरोति रोरुतः रोरुवति, रोरवीषि रोरोषि रोरुथः रोरुथः, रोरवीमि रोरोमि रोरुवः रोरुमः इति लट्लकारे रूपम्। भवतु। अवगतं वा? त्रिधा बद्धो ऋषभो रोरवीति, रोरवीति इत्यत्र गुणप्रसक्तिः प्रसक्तिरस्ति, तस्य अनेन सूत्रेण न निषेधः, गुणप्रसक्तिर्भवत्येव। अत्र आर्धधातुके इति पदाभावे तावत् अत्रापि दोषः स्यात्, अत्रापि गुणनिषेधः स्यात्, धातुलोपः जायते इति कृत्वा। इदानीं स दोषः नास्ति। अवगतं वा? अवगतं महोदय। इदानीं अपि भवान् स्मरति त्रिधा त्रिधा रू त्रिधा what are the three shouts the bull makes? त्रिधा बद्धा, त्रिषु स्थानेषु बद्धः, कंठे त्रिषु स्थानेषु बद्धः. Okay. So the shouting is only one. Shouting is one, but it has been tied at 3 places. 3 places. Okay. Tridha baddha. Okay. त्रिषु स्थानेषु बद्धः अयं वृषभः रोरवीति शब्दं करोति, भृशं शब्दयति। वेदपङ्क्तिः किल? वेदस्य वाक्यं। This is in Bhemiji quotes, right? Bhemiji quotes it in this thing first. Starts like that, I think. स्यात् व्याकरणस्य महिमा उच्यते महाभाष्ये। तत्र व्याकरणं किमर्थमध्येयम् इति चेत् एतदर्थमध्येयं त्रिधा बद्धो ऋषभो रोरवीति महोदेवो मर्त्याम् आविवेश इति वेदस्य मन्त्रमुद्घोषयति भाष्यकारः। एतदर्थं व्याकरणम् अध्येयम्। अवान्तरप्रयोजनेषु मुख्यं प्रयोजनं तावत् लघुत्वेन अस्तु, तत्र मुख्यं प्रयोजनं लाघवेन शब्दज्ञानं, वेदाङ्गत्वेन वेदाङ्गस्य अध्ययनम् इत्यादिकं सर्वं वर्ण्यते। तत्र अवान्तरप्रयोजनानि उच्यन्ते। व्याकरणस्य प्रयोजनं किम् इति चेत् अवान्तरप्रयोजनानि बहुधा निरूप्यते। तत्र एकम् उदाहरणं त्रिधा बद्धो ऋषभो रोरवीति
महोदेवो मर्त्याम् आविवेश। तत्र भाष्यकारः इदं मन्त्रम् उपन्यस्यति। तत्र उच्यते रोरवीति कथं कथं तत्र वृषभः कुत्र बद्धः तजोस्य पादा द्वे शीर्षे सप्तहस्ता त्रिधा बद्धो वृषभो रोरवीति महोदेवो मर्त्याम् आविवेश इति तत्र चत्वारि शृङ्गा त्रयोस्य पादा द्वे शीर्षे सप्तहस्तास्तोऽस्य इति तत्र कृत्स्नस्य मन्त्रस्य भागः। तत्र चत्वारि शृङ्गाः इति सर्वमत्र वर्तते। तत्र भागः उच्यते रोरवीति भवतु। इदानीं सूत्रार्थे एकः अन्यः अंशः परिगृह्यते। यदि सूत्रे इक्परिभाषा अपि तत्र इक्परिभाषायाः साक्षात् निषेधः नास्ति, परन्तु इक्स्थानिकस्यैव गुणवृद्धेः निषेधः अनेन सूत्रेण भवति। यदि इक्स्थानिकः नास्ति, इक्स्थानिको गुणः इक्स्थानिका च वृद्धिः यदि नास्ति चेत् तर्हि इदं सूत्रं न गच्छति। धातोरवयवस्य लोपे आर्धधातुके परे यदि भवति तस्मिन्नेव आर्धधातुके परे यदि इकः एव स्थाने गुणवृद्धिः प्राप्नुतः ते एव न भवतः इत्येव अर्थः। अवगतं वा? अस्य सूत्रस्य कः अर्थः इति चेत् यस्मिन्नार्धधातुके परे धातोरवयवस्य लोपः भवति तस्मिन्नेव आर्धधातुके परे यदि इकः स्थाने गुणवृद्धिः प्राप्नुतः तेन भवतः इति सूत्रार्थः। यदि इकः स्थाने इति नास्ति चेत् तर्हि कुत्र दोषः स्यात् इति चेत् इक इत्येव अभाजि रागः इति। अभाजि इति एकं पदम्। अभाजि इति कुत्र उच्यते इदम् इति चेत् भंजो आमर्दने इति धातुः। हिंदी में मसलना कहते हैं, या तो छेदन करना। आमर्दनम, मर्दनम, मसलनम, मसलना इसको हिंदी में मसलना कहते हैं। तो आमर्दनम छेदनम, भंजो इति धातोः आमर्दनम इत्यर्थः। तत्र भंज इति धातुः, भंज इति धातोः कर्मणि लुङ्लकारः प्रयुज्यते। लुङ्लकारे किं भवति? च्लिलुङि च्लेः सिच् प्राप्नोति। तत्र सिचं बाधित्वा किं भवति? चिण् प्रत्ययो भवति। चिण् भावकर्मणोः इति सूत्रम्। चिण् भावकर्मणोः इति सूत्रं किं भवति? भावे कर्मणि च चिण् प्रत्ययो भवति। चिलि शब्दस्य चिलि प्रत्ययस्य स्थाने सिचं बाधित्वा चिण् प्रत्ययः भवति। आत्मनेपदम् अस्ति, कर्मणि लकारः इति कृत्वा आत्मनेपदं भंज चिण् त इति स्थितिः। तस्य त इति आत्मनेपदस्य चिणो लुक् इति सूत्रेण लोपः भवति। भंज चिण् इत्यस्य इकारः, चकारः कथं गच्छति? चिण् प्रत्ययस्य चकारः केन सूत्रेण गच्छति? चुटु चुटु चुटु। नकारः हलन्त्यम्, एवं च इकारः अवशिष्यते। एवं भंज इ इति स्थितिः। भंज इ इति स्थितौ तकारः चिणोलुक् इति सूत्रेण अपगच्छति। भंज इति धातोः इदानीं यकारः वर्तते। भंज इति उपधायाम् अनुनासिकः वर्तते, तस्य अनुनासिकस्यापि लोपः भवति। केन सूत्रेण इति चेत् भंजेश्च चिणि इति एकं सूत्रं कुत्र अस्ति? षष्ठाध्यायस्य चतुर्थे पादे वर्तते। चतुर्थे पादे अस्ति 6.4। बहु दूरं सङ्क्रान्तव्यमिति नास्ति, आदौ एव वर्तते। तत्र प्रायेण भंजेश्च चिणेशास इदङ्गलोः शाहौ तेर्जः 40 मध्ये स्यात्। 30तः 40 मध्ये पश्यन्तु एकवारं। 33 पश्यन्तु, तत्र भंजेः चिणि लोपः भवति। कस्य लोपः भवति? तत्र उपरि एकं सूत्रं स्यात्, किमिति? अनिदितां हल उपधायाः किन्ति इति सूत्रम्। अनिदितां हल उपधायाः किन्ति इति एकं सूत्रं स्यात्। पश्यन्तु, अस्ति वा? अस्ति वा? तत्र उपधायाः इति पदं वर्तते।
उपधायाः इति पदं वर्तते, तम् अनुवर्तयन्तु अत्र। अनिदिताम् अलोपधायाः इति। तस्मादपि एकं सूत्रं पूर्वं लोपः इति पदं वर्तते। किं सूत्रं स्यात्? स्नानलोपः 23rd लोपः इति पदम् अनुवर्तते। तस्य अनन्तरम् अनिदिताम् हल उपधायाः इति सूत्रात् उपधायाः इति अनुवर्तते। तद् उभयम् अत्र योजयन्तु। कुत्र? भञ्जेः चिणि, भञ्जेः उपधायाः चिणि प्रत्यये परतः लोपः भवति। महोदय, अत्र सूत्रार्थः नलोपः नकारलोपः भवति विकल्पेन इति। नकार एव अयं, नकारस्य च्युत्वं जातः। स्तोष्टुनास्तुः इत्यनेन चर्तभूतः, सोरि च्युत्वभूतः। नकारस्य किं भवति? स्तोष्टुनास्तुः इत्यनेन जकारे परे तस्य नकारस्य तवर्गपञ्चमस्य चवर्गपञ्चमादेशः जायते। यदि नकारः उपधायां नास्ति चेदपि लोपः भवति किल? भञ्ज इत्यत्र तावत् नकार एव अस्ति। नकारः अस्ति, उपधायाम् अस्ति। उपधायामपि उपधा अस्ति वा न वा? उपधा अस्ति, अत्र तु अस्ति। अत्र काशिकायाः सिद्धान्तकौमुद्याः सूत्रार्थः अपि नकारलोपः इत्येव अस्ति। उपधा इति तत् सुलभं कृतं तैः। उपधा तु अत्र तावत् नकारः एव अस्ति इति कारणेन साक्षात् नकारम् उपदिशन्ति। वस्तुतः तत्र नकारः नानुवर्तते, अथवा नकारः स्यात्, स्नात् न नकारः नास्ति, तत्र साक्षात् उपधायाः इत्येव अनुवृत्तिर्वर्तते। अत्र उपधा मध्ये नकारः अस्ति इति कारणेन उपधालोपः भवतु। अत्र भञ्जेः उपधायाः लोपः भवति कदा? चिणि प्रत्यये परतः। अत्र चिण् अस्ति वा? भञ्ज इ इति स्थितिः। अयम् इकारः चिण् प्रत्ययस्य एव खलु इकारः। चिण् प्रत्यये परे उपधायाः ञ इत्यस्य लोपः भवति, लोपः जातः। इदानीं चिण् प्रत्ययः आर्धधातुकसंज्ञकः अस्ति वा न वा? अस्ति। आर्धधातुकं निमित्तीकृत्य लोपः जायते वा न वा? जायते। इदानीम् आर्धधातुकमाश्रित्य धातोः अवयवस्य लोपः जातः। इदानीं तस्मिन्नेव आर्धधातुके परे अत उपधायाः इति वृद्धिः प्राप्नोति। इदानीं लोपे जाते, इदानीम् उपधा कः? इदानीम् अकारः। अकारः। तस्य अकारस्य अत उपधायाः इति वृद्धिप्रसङ्गः। इदानीम् इदं सूत्रं गच्छेत् तत्र। अरे आर्धधातुकं निमित्तीकृत्य धातोरवयवस्य लोपः, तस्मिन्नेव आर्धधातुके परे वृद्धिप्रसङ्गः, निषेधयामि इति। परन्तु उच्यते इकः स्थाने ये गुणवृद्धिः तेन भवतः। अत्र तु अत उपधायाः इति उपधास्थाने अकारम् उच्चार्य तत्र विधीयते। इक्स्थानिका वृद्धिर्नास्ति, अतः अस्य सूत्रस्य प्रसङ्गः नास्ति, वृद्धिर्भवति साक्षात्। इदम् उदाहरणम् अस्ति। एवं च अभाजि इति एतत् इक् शब्दस्य उदाहरणं। यदि सूत्रे इक् पदं नास्ति चेत् इकः ये गुणवृद्धिः तेन भवतः इति सूत्रार्थः न चेत् वर्ण्यते, तर्हि अभाजि इत्यत्रापि दोषः स्यात्। अभाजि इत्यत्रापि वृद्धिप्रसङ्गः वारितो भवति। वृद्धिप्रसङ्गः वारितश्चेत् भवति। अतः यस्मिन्नेव आर्धधातुके धातुलोपः तस्मिन्नेव वृद्धिरपि, परन्तु सा इक्स्थानिका नास्ति। सा वृद्धिः इक्स्थानिका नास्ति, उपधास्थानिका वृद्धिः, उपधायाः अकारस्थानिका वृद्धिः। अतः तत्र निषेधः नैव प्रवर्तते। अवगतं वा? अवगतम्। एवमेव एकमन्यदुदाहरणं रागः इति। इदं किञ्चित् सुलभमस्ति।
रञ्ज इति धातुः, रञ्जरागे इति धातुः, रञ्जरागे इति धातोः घञ् प्रत्ययः भवति। कस्मिन् अर्थे? भावे, रञ्जनम् इत्यस्मिन् अर्थे, रङ्गना इस अर्थ में घञ् प्रत्यय, रङ्गना इत्यस्मिन् अर्थे रञ्जरागे इति धातोः घञ् प्रत्ययो भवति। घञ् प्रत्यये भवति तर्हि किं भवति? तत्रैव पश्यन्तु एकवारं। भञ्जेस्य चणि सूत्रं दृष्टं खलु, 6-4। तत्रैव अनिदितां हलोपधाय इति सूत्रस्य अनन्तरं रञ्जेश्च इति सूत्रं वर्तते। 26, yes। रञ्जेश्च, तस्य अनन्तरम् एकम् अन्यत् सूत्रं वर्तते, घञ् च भावकरणयोः इति। घञ् प्रत्यये परे अपि किं भवति? रञ्ज इति धातोः उपधायाः लोपः भवति। घञ् प्रत्ययः कीदृशः स्यात् इति चेत् भावे विहितः अथवा करणे विहितः चेत्, भावे करणयोः, भावे करणे च विहिते घञ् प्रत्यये परे रञ्ज इति धातोः उपधायाः नकारस्य लोपः भवति। लोपः जायते, घञ् च भावकरणयोः इति लोपः जातः। रज् इति धातु, रञ्ज इति आसीत्, उपधालोपे जाते रज् इति धातु। इदानीम् अत्रापि घञ् प्रत्ययः इञ्त् अस्ति वा? घञ् प्रत्ययः इञ्त् अस्ति, इन् अस्ति इति कारणेन वृद्धि प्राप्नोति, अत उपधायाः इति। वृद्धि प्राप्ति तत्र इदं सूत्रं स्यात्। आर्धधातुके परे धातोरवयवस्य लोपः, तस्मिन्नेव आर्धधातुके परे वृद्धेरपि प्रसङ्गः न भवति इति चेत् न, अत्र इक्स्थानिकः नास्ति, अतः वृद्धिः प्राप्नोत्येव, निषेधः नैव भवति। रञ्ज इति धातुः नकारलोपे जाते अपि राज इति भवति, तस्य जकारस्य चजोः कु घिण्यतोः, चचोः कु घिण्यतोः इति विसर्गः लुप्तः स्यात्। चजोः कु घिण्यतोः इति सूत्रेण कुत्वं भवति, जकारस्य गकारादेशः जायते, रागः इति सूत्रम्, पदम्। अवगतं वा? अवगतम्। आं महोदय, अवगतम्। अत्रापि पूर्ववत् आर्धधातुके परे एव धातुलोपः, तस्मिन्नेव आर्धधातुके वृद्धिः, तथापि इक्स्थानिकायं नास्ति वृद्धिः इति कारणेन इदं सूत्रं न गच्छति। इदानीं बहुव्रीहि आश्रयणं किमर्थम्? बहुव्रीह्याश्रयणं किम् इति पृच्छति सूत्रकारः। नाम यदि धातोः लोपः, धातुलोपः इति षष्ठीतत्पुरुषम् आश्रयामः, धातोः लोपः, धातुलोपः, धातोरवयवस्य लोपः यदा भवति तदा किं न भवति? आर्धधातुकम् आश्रित्य गुणवृद्धिः न भवतः इति उभयविशेषणम् अकृत्वा केवलं धातुलोपः इति एकमेव कुर्मः चेत् तर्हि किं किं स्यात् दोषः? यस्मिन्नेव आर्धधातुके परे धातोरवयवस्य लोपः, तस्मिन्नेव आर्धधातुके परे ये गुणवृद्धि तेन भवतः इति नियमः किमर्थम् इति बहुव्रीहि आश्रयणं किम् इति सूत्रस्य, इति प्रश्नस्य आशयः। एवमेव सूत्रार्थः किमर्थं क्रियते? धातोर्लोपः इति धातुलोपः, षष्ठीतत्पुरुषसमासः, तस्मिन् धातुलोपे, तस्मिन् धातोः लोपे सति किं न भवति? आर्धधातुकम् आश्रित्य ये गुणवृद्धिः प्राप्नुतः तेन भवतः इति एवं क्रियते चेत् को दोषः भवति? तत्रापि इष्टसिद्धिर्भवति खलु। लोलुवः पोपुवः इत्यत्र धातोरवयवस्य लोपे जाते, लोलूय इति आसीत्, यकारस्य लोपे जाते, आर्धधातुकम् आश्रित्य ये गुणवृद्धिः प्राप्नुतः तेन भवतः इति सूत्रार्थं वर्णयन्ति चेत् षष्ठीसमासे अपि दोषः नास्ति। किमर्थं बहुव्रीहि आश्रयणं क्रियते? षष्ठीतत्पुरुषसमासः सुलभः, बहुव्रीहिसमासाश्रयणे तावत् क्लेशः, अन्यपदार्थस्य परिकल्पनं कर्तव्यं। षष्ठीतत्पुरुषे तावत् उत्तरपदप्रधानं भवति, पदं तत्रैव अस्ति, अन्यत् किमपि परिकल्पनं कर्तव्यं नास्ति। बहुव्रीहिसमासे किं भवति क्लेशः? कोऽयं क्लेशः इति चेत् अन्यपदार्थस्य परिकल्पनं कर्तव्यं। यदि उक्तं चेत् तर्हि सुलभं भवति, यदि नोक्तं तर्हि क्लेशः भवति। कस्य इदं विशेषणम् इति? बहुव्रीहिसमासः विशेषको भवति खलु। लम्बोदरः
इति लम्बोदरशब्दस्य उच्चारणात् समनन्तरं गणेशस्य अपबोधः न भवति। लम्बोदरः गणपतिः इति यदा भवति तदा एव ओहो अयं लम्बोदरः अमुम् अर्थं बोधितुम् आगतः इति विशेषणवाचकं पदं भवति खलु। बहुव्रीहिसमासे अर्थस्य सुतरां बोधः अथवा वाक्यार्थः सुतरां न बुध्यते। तावत् बहुव्रीहि षष्ठीतत्पुरुषे तावत् उत्तरपदप्रधानं भवति। राजपुरुषमानय इति उच्यते चेत् तर्हि पुरुषस्य आनयन साक्षात् क्रियते। कुतः? पुरुषशब्दः प्रधानो भवति। तत्र प्रधानभूतः पुरुषशब्दः अस्ति, राजसम्बन्धिनं पुरुषम् आनीयते तत्र। परन्तु बहुव्रीहिसमासे क्लेशः वर्तते यत् अन्यपदार्थस्य परिकल्पनं कर्तव्यम्। एवं स्थिते किमर्थं बहुव्रीहि आश्रयणं क्रियते? षष्ठी तत्पुरुषसमासे अपि इष्टसिद्धिर्भवति, लोलुवः पोपुवः इत्यत्र इति कश्चित् पृच्छति, बहुव्रीहिसमासः किमर्थं करोति भवान् इति। अतः उच्यते तत्समाधानमाह क्नोपयति प्रेद्धम् इति। बहुव्रीहिसमासाश्रयणं किं? क्नोपयति प्रेद्धम्। क्नोपयति इति एकं पश्यन्तु उदाहरणं। किमिदं क्नोपयति? क्नूयि इति धातुः, क्नूयि इति धातुः। तस्मात् हेतुमति च इति सूत्रात् णिच् प्रत्ययः भवति। हेतुमत् णिच्। क्नूयि इति धातोः किम् अवशिष्यते? क्नूयि यकारान्तः अयं धातुः ईकारः लुप्यते। इदानीं क्नूयि इति धातोः णिच् प्रत्ययः अर्तिह्रीव्ली री क्नूयि क्ष्मायातां पुग्नौ इति सूत्रम्। सप्तमाध्यायस्य चतुर्थे पादे इदं सूत्रम्। अर्तिह्रीव्ली री क्नूयि क्ष्मायातां पुग्नौ। किमपि अनुवृत्तिर्नास्ति, सर्वम् अत्रैव अस्ति। अर्ति इत्यस्य को अर्थः? ऋगतो इति धातुः। अर्ति ह्री व्ली री क्नूयि इति एतेषाम् अङ्गानां पुगागमो भवति कदा? नौ परतः। अर्ति ह्री व्ली री क्नूयि क्ष्मायि आताम् आकारान्तानां च अङ्गानां किं भवति? पुगागमो भवति कदा? नौ परतः। 7-4 मध्ये अस्ति, पश्यन्तु एकवारम्। चतुर्थपादे नास्ति, तृतीये पादे अस्ति, क्षम्यताम्। तृतीयपादे 36तमं सूत्रम्। एवं च पुगागमः क्रियते। क्नूयि इत्यस्य पुगागमः। पुगागमः इदानीं कस्य? अङ्गस्य पुगागमः। अतः अङ्गस्य अन्ते भवति। अङ्गं किं? क्नूयि अङ्गं, तस्य पुगागमः क्नूयि इत्यस्य अनन्तरं भवति। इदानीं क्नूयि पु णिच् एवं स्थितिः। क्नूयि पुक् णिच्, णिच् इत्यस्य इकारः। इदानीं पुगागमस्य पकारः, तस्मिन् पकारे परे किं भवति? क्नूयि इति यकारस्य लोपो व्योर्वले इति लोपः जायते वा? आम्। लोपो योर्वले इत्यस्य प्रसङ्गः अस्ति। वल् प्रत्याहारे भवति पकारः, तस्मिन् परे यकार वकारयोर् लोपः इति कृत्वा यकारस्य लोपः जायते। इदानीं क्नू पुक् णिच् इति स्थितिः। इदानीं धातोरवयवस्य लोपः जातः वा? आम्, यकारस्य लोपः जातः। इदानीम् आर्धधातुकं निमित्तीकृत्य जातः वा? न। तर्हि किं निमित्तीकृत्य? धातुमेव। धातोरवयवे परे धातोरवयवस्य लोपः खलु। पुगागमः कस्य अस्ति? धातोरेव अस्ति, अङ्गस्यैव अस्ति। पुगागमः कित् अस्ति? कित् कस्य भवति इति चेत् तस्यैव अन्तावयवः पुक् स्यात्। किदागमाः ये भवन्ति, किदागमाः यस्य उच्यन्ते तेषाम् अन्तावयवाः भवन्ति। इत्युक्ते क्नूयि इति धातोः अन्तावयवः इत्युक्ते पकारोऽपि धातु एव, धातु अवयवभूतः एव। नाम धातोरवयवम् आश्रित्य धातोरवयवस्य लोपः जायते। अवगतं वा?
इदानीं बहुव्रीहि समासः नास्ति इति मन्यामहे। बहुव्रीहि समासः नास्ति, धातोः लोपः, धातुलोपः इति सूत्रार्थः। षष्ठी तत्पुरुष समासः। धातोरवयवस्य लोपे जाते, धातोरवयवस्य लोपः जातः, आर्धधातुकं निमित्तीकृत्य यदि गुणो भवति तर्हि न भवति गुणः इति सूत्रार्थः भवति चेत् षष्ठी तत्पुरुषमाश्रित्य तर्हि अत्रापि गुणनिषेधः स्यात्। पुगन्धलघूपधस्य चेत् प्राप्तिरस्ति, पुगन्तमस्ति इति कारणेन अत्र लघूपधः नास्ति, क्रू इति दीर्घः, तथापि पुकि परे यत् इक् तस्य गुणो भवति। पुगन्तलघूपधस्य च इति सूत्रात् पुगन्तानां इकः गुणो भवति इति कृत्वा निच् प्रत्यये परे उपधायां किमस्ति, ऊकारः अस्ति, तस्य किं भवति, गुणो भवति। इदानीं धातोरवयवस्य लोपः इति धातुलोपः इति षष्ठी तत्पुरुषः आश्रितो भवति तर्हि अत्रापि दोषः स्यात्। धातोरवयवस्य लोपः जायते, परन्तु आर्धधातुकं निमित्तीकृत्य नास्ति। बहुव्रीहि आश्रयणं किमर्थम् अपेक्षितं, सूत्रे बहुव्रीहि समासः किमर्थम् अपेक्षितः इति चेत् अन्यपदार्थः आर्धधातुकं भवति। धातोरवयवस्य लोपः यस्मिन्, यस्मिन् कस्मिन्, आर्धधातुके, आर्धधातुके परे यदि धातोरवयवस्य लोपः तस्मिन्नेव आर्धधातुके गुणवृद्धि यदि, तर्हि तत्र निषेधः। अत्र तावत् निषेधः नेष्यते। अत्रापि प्रसक्तिः स्यात् यदि बहुव्रीहि समासः अनाश्रितः स्यात्। अवगतं वा? अवगतम्। इदम् उदाहरणं मां प्रसीदयति। मनं प्रसीदयति, मनःप्रसादनं करोति। पुगन्तलघूपधस्य च इति पुगन्तलक्षणः गुणः, न तु उपधालक्षणः। लघूपधः नास्ति अत्र, पुगन्तलक्षणः अत्र गुणः। क्नोपि, तदनन्तरं शप् तिप्, क्नोपे अति क्नोपयति इति रूपं, क्नोपयति इति रूपम्। अत्र धातुलोपः अस्ति, परन्तु आर्धधातुकनिमित्तः नास्ति। अवगतं वा? षष्ठीसमासे तावत् दोषः अत्रापि स्यात्। एवमेव प्रेद्धम्, इदं तु अत्यन्तं सुन्दरम् उदाहरणं। प्रेद्धम् इति, प्रेद्धं किमस्ति, प्रपूर्वकस्य इ इन्धी दीप्तौ इति धातोः क्तप्रत्ययः। इ इन्धी दीप्तौ इति धातुः, इन्ध इति धातुः, यकारः लुप्यते, ईकारोऽपि लुप्यते, इन्ध इति धातुः, क्तप्रत्ययः, निष्ठाप्रत्ययः। नकारस्य लोपः जायते अनिदितां हल उपधायाः इति सूत्रेण 6.4 मध्ये इदानीं दृष्टं खलु अस्माभिः। भञ्जेश्च चणि घञ् च भावकरणयोः इत्यादि सूत्राणाम् अनिदितां हलोपधायाः इति सूत्रम् अनुवर्तते तत्र 6.4.24। लब्धं वा? आम् आं महोदय। किन्तु इदं तु इदित् धातुः अस्ति वा नास्ति? नास्ति नास्ति, ईदित् अस्ति इदम्। धन्यवादः। ईदित् दीर्घ। अनिदिताम् अङ्गानाम् उपधायाः नकारस्य लोपः भवति कदा? किति ङिति च परे। अत्र कित् अस्ति, क्तप्रत्ययः कित् अस्ति, तस्मिन् परे ईकारः ईदितङ्गं नास्ति, ईदितङ्गमतः अत्र उपधाभूतस्य नकारस्य लोपः भवति। अनिदिताम् अङ्गानां किं भवति, उपधायाः नकारस्य लोपः भवति। तेन किं भवति, नकारस्य लोपः जायते। इदानीं धातोरवयवस्य लोपः जातः। इद् ध इद् त तस्य झषस्ततोर्धोधः जलां जचषि इति सर्वं कृत्वा इद्धम् इति रूपम्। इद्धम् इद्धम्, इद् तम् इद्धम् इति रूपं जातम्। इदानीं प्र इति उपसर्गेण तस्य योगं कुर्वन्तु। प्र प्लस् इद्धम्, प्र प्लस् इद्धम्। इदानीं धातोरवयवस्य लोपे जाते, धातोरवयवस्य लोपे जाते अथवा आर्धधातुके परे, आर्धधातुके परे धातोरवयवस्य लोपे जाते किं न भवति,
गुणो न भवति इति सूत्रार्थः। इदानीं प्र प्लस इद्धम् इत्यत्र आद्गुणस्य प्रसक्तिः, आद्गुणस्य प्रसक्तिः। आद्गुणः कुत्र भवति? अवर्णात् अचिपरे पूर्वपरयोः स्थाने गुणो भवति। इकारस्यापि गुणः अकारस्यापि गुणः खलु। पूर्वपरयोः स्थाने एकादेशः, एकः पूर्वपरयोः इति अनुवृत्तिः तत्र। एकः पूर्वपरयोः, पूर्वे पूर्वस्य परस्य च उभयोः स्थाने एकादेशः भवति। इदानीम् एकादेशः विधीयमानः धातोरपि भवति, उपसर्गस्यापि च भवति, अकारस्यापि भवति, इकारस्य च भवति। इक् स्थाने अस्ति इति कारणेन इकः स्थाने गुणः भवति। धातोरवयवस्य लोपे सति आर्धधातुके परतः इकः स्थाने गुणवृद्धिः न भवतः इति कृत्वा अत्रापि गुणनिषेधः प्राप्नोति। प्रेद्धम् इति एकारादेशः न स्यात्। बहुव्रीहिसमासाश्रयणे तावत् उभयविशेषणं तस्य भवति आर्धधातुकस्य। आर्धधातुके परे गुणवृद्धि, आर्धधातुके परे धातोरवयवस्य लोपः इति उभयम् आर्धधातुकविशेषणम्। अत्र आर्धधातुकनिमित्तीकृत्य उपधालोपः जातः, धातुलोपः जातः। तस्मिन्नेव आर्धधातुके परे इकारस्य गुणप्रसक्तिरासीत्, तस्य निषेधः जातः। केन? नितिचा इत्यनेनैव। तप्रत्यये परे गुणो न भवत्येव। तदनन्तरम् आद्गुणः इति उपसर्गस्य धातोरवयवस्य इकारस्य च मध्ये ये गुणवृद्धिः प्राप्नुतः तेऽपि न भवतः इति स्यात्। तं वारयति। बहुव्रीहि आश्रयणे सति अयं दोषः न भवति। अवगतं वा? अवगतम्। अत्र धातुलोपः आर्धधातुकनिमित्तकः, गुणः धातु उपसर्गगत वर्णाश्रयः। भिन्ननिमित्तकत्वात् लोपगुणयोः न अत्र निषेधः। लोपः अन्यनिमित्तकः, गुणः अन्यनिमित्तकः इति कृत्वा तत्पुरुषसमासे सति दोषः स्यात्। आर्धधातुके परे धातुलोपे सति गुणवृद्धिः न भवतः इति कृत्वा अत्र गुणवृद्धिः निषेधः स्यात्। यं किमपि निमित्तम् आश्रित्य तत्र गुणवृद्धिः प्राप्नोति तं सर्वं बाधते यदि तत्पुरुषसमासः स्यात्। बहुव्रीहिसमासाश्रयणे तावत् दोषः नास्ति। मनोहरम् उदाहरणम्। अस्तु, अवगतं वा सर्वं? महोदय, बहुव्रीहि समास का थोड़ा सा इतना बढ़िया नहीं समझा है जितना पहले का समझा है। ठीक है। अब धातुलोप शब्द जो है ना, धातुलोप, धातुलोप से हम किसका विशेषण कर रहे हैं? धातुलोप ये जो पद है ये बहुव्रीहि समास है। इससे क्या विशेषित होगा? बहुव्रीहि समास जो होता है वो हमेशा विशेषक पद होता है, विशेषण होता है, वो किसी का विशेषण होता है वो। बराबर। जैसे हम लंबोदर कहते हैं, पीतांबर कहते हैं, जो भी शब्द कहते हैं बहुव्रीहि समास का, वो किसी ना किसी का विशेषण पद होता है ना। हाँ। तो यहाँ पर अगर हम षष्ठी तत्पुरुष करेंगे तो ये किसी का विशेषण नहीं बन सकता। क्यों? क्योंकि उसमें उत्तर पदार्थ प्रदान हो जाता है, उसका जो पूर्व पद है वो सिर्फ विशेषण हो सकता है, उस पूरा समस्त पद विशेषण नहीं होता है, नहीं, है ना। हाँ, जैसे राजपुरुषः कहेंगे तो पुरुष जो है वो विशेषित है, उसका जो पूर्व पद जो राजा है वो उसका विशेषण है ना। राज विशिष्ट, राज संबंधी पुरुष। तो यहाँ पर हमें किसी और दूसरे पद की कोई अपेक्षा नहीं होती है, क्योंकि हमने षष्ठी तत्पुरुष में वहीं पर प्रधान पद भी देख लिया, उसका विशेषण पद भी देख लिया। परंतु बहुव्रीहि समास में क्या होता है, वो दोनों ही पद कोई दूसरे पद की अपेक्षा रखते हैं, क्योंकि ये दोनों ही समस्त पद बनने के बाद वो कोई तीसरा पद का विशेषण बनते रहते हैं, है ना। अन्य पदार्थ का, अन्य पदार्थ प्रधान होते हैं, तो ये दो पद हैं, ये उसका विशेषण होते हैं। तो अभी धातुलोप पद से हम किसको विशेषण कर रहे हैं? इस पद को धातुलोपः, धातोरवयवस्य लोपः यस्मिन् तत् धातुलोपम, जिसके परे रहते धातु का अवयव का लोप हो, वह क्या होगा? जो पर में है वो, है ना। वो क्या है? वो आर्ध धातु है,
क्योंकि सूत्र में आर्ध धातु के शब्द का पाठ किया हमने। तो आर्ध धातु को हम विशेषण कर रहे हैं धातु लोप पद से। कैसा आर्ध धातुक? वो आर्ध धातुक जिसके पर रहते धातु का अवयव का लोप हो, वो आर्ध धातुक कह रहे हैं हम लोग। धातु लोप शब्द से हम आर्ध धातुक को विशेषण कर रहे हैं। इसका मतलब क्या हुआ कि ये आर्ध धातुक ऐसा वैसा आर्ध धातुक नहीं है, ये ऐसा आर्ध धातुक है जो धातु का अवयव का लोप का निमित्त हो रहा है। धातु का जो अवयव है उसका जो लोप है उसका ये निमित्त बन रहा है आर्ध धातुक। ये सामान्य आर्ध धातुक नहीं है, ये धातु का जो अवयव है उसका लोप के निमित्तक है। धातोरवयवस्य लोपः यस्मिन् तत् आर्ध धातुकम धातु लोपम तस्मिन् आर्ध धातुके धातु लोपे। तो धातु लोपे आर्ध धातुके ये जो दो पद है ना, ये उसमें धातु लोपे ये जो है ये विशेषण है किसका? आर्ध धातुके का। जी। आर्ध धातुके में भी सप्तमी है, ये भी सप्तम्यंत है। तो आर्ध धातुके ये विशेष्य पद है, धातु लोपे ये विशेषण है। जी। हाँ, तो जब जब भी हम आर्ध धातुके कहेंगे तो उसमें ये विशेषण भी जुड़ता रहेगा, धातु के अवयव का लोप का निमित्त हो। हाँ, और साथ मतलब ऐसा अर्ध धातु जो धातु के लोप का निमित्त होगा, ऐसा ऐसा अर्ध धातु। और वैसे उसी अर्ध धातु के पर रहते गुण वृद्धि की प्राप्ति हो। जी। गुण वृद्धि का भी अनुवृत्ति हो रही है उसमें, गुण वृद्धि शब्द का। तो ये जो आर्ध धातुक है ये धातु अवयव का लोप का भी निमित्त है, साथ ही साथ ये गुण वृद्धि का भी विधायक है। हाँ, तब और वो इक के स्थान में गुण वृद्धि का विशेषण हो और विधायक हो। हाँ, ये जो आर्ध धातुक जो धातु का अवयव का लोप का निमित्त है, साथ ही साथ ये वृद्धि का विधान भी कर रहा हो, और वो वृद्धि का विधान इक के स्थान में कर रहा, गुण वृद्धि का विधान इक के स्थान में कर रहा हो, तब ये सूत्र जाता है और वो कहता है यहाँ पर वो गुण वृद्धि नहीं होंगे। अब इसका उदाहरण हमने देखा, ये लोलुवः, पोपुवः इत्यादि, मरिमृजः इत्यादि उदाहरण हमने देख लिया। तो एक धातु का अवयव का लोप के लिए क्या निमित्त हो रहा है? वहां पर अच प्रत्यय निमित्त हो रहा था। अच प्रत्यय के परे रहते यंग प्रत्यय का लोप कर रहे थे हम लोग। हाँ। तो अच प्रत्यय जो था वो आर्ध धातुक था और वो साथ ही साथ धातु के अवयव का लोप का निमित्त भी बन रहा था। निमित्त भी है। हाँ, तो उस प्रत्यय के परे रहते ऐसा आर्ध धातुक जो धातु का अवयव का लोप का भी निमित्त हो, उसी प्रत्यय के परे रहते गुण का भी प्राप्त हो रहा था। तो इस सूत्र ने जाकर उसको निषेध कर दिया। अब सूत्रकार के ऊपर आक्षेप करते हैं ये बहुव्रीहि षष्ठी तत्पुरुष कर दीजिए। बहुव्रीहि समास का कोई जरूरत नहीं। बहुव्रीहि समास जो है आपको अन्य पदार्थ की परिकल्पना करनी होती है जी, है ना। षष्ठी तत्पुरुष जो है उसी में संपन्न हो जाता है। उसमें जो है शब्द का प्रधान अप्रधान सब कुछ उसी में होता है, तो हमें तीसरे पद की कल्पना करने की जरूरत नहीं होती है जी। हाँ, तो इस कारण यहाँ धातोः लोपः, धातु लोपः षष्ठी तत्पुरुष कर दिया हमने। धातु का अवयव का लोप हो तब सप्तमी का सती सप्तमी कर देंगे। धातु के अवयव का लोप हो जाने पर ये अर्थ आएगा। धातु का जो अवयव है उसका लोप हो जाने पर आर्ध धातु के परे रहते जो गुण वृद्धि प्राप्त होते हैं वो नहीं होंगे। ये सूत्र अर्थ करेंगे तो भी लोलुवः पोपुवः इष्ट सिद्ध हो जाएंगे आपके जी। हमने क्या देखा, धातु का अवयव का जो लोप था वो हो गया, यहाँ पर यंग प्रत्यय का लोप कर दिया हमने। लोलूय उस यकार का लोप हो गया। तो धातु के अवयव के लोप हो जाने पर आर्ध धातु के परे रहते गुण वृद्धि के प्राप्त हो रहे हैं। यहाँ पर इस प्रत्यय को परे मानकर गुण का प्राप्त हो रहा है, तो यहाँ वो गुण नहीं होंगे। तो षष्ठी तत्पुरुष से समास का आश्रयण से भी आपको इष्ट सिद्धि जब हो रहे हो या निषेध का जो प्राप्ति है, निषेध को हम लगा सकते हैं, तो क्यों हम बहुव्रीहि समास का आश्रयण करें?
सुलभ मार्ग से हमें इष्ट सिद्धि हो सके तो हम क्यों कठिनाई का मार्ग अपनाएं? बहुव्रीहि समास जो है वो क्लेशजनक है, क्योंकि हमें दूसरी तीसरी पद की कल्पना करनी होती है। तो इस कारण उन्होंने कहा कि षष्ठी सत्पुरुष की ही आश्रय कर ले, क्यों बहुव्रीहि समास का आश्रय कर रहे हैं? तो कहा कि नहीं नहीं नहीं, ऐसे नहीं करेंगे तो हम दोनों के विशेषक नहीं बना सकते उसको। धातु के अवयव का लोप हो जाने पर आर्ध धातु के परे रहते गुण नहीं होंगे, इतना ही षष्ठी तत्पुरुष समास का आश्रय करेंगे तो क्नोपयति प्रेद्धम इत्यादि जगहों पे दोष आने लग जाएगा। इष्ट सिद्धि तो हो जाएंगे, लोल वह पोप वह तो सिद्ध हो जाएंगे, परंतु क्नोपयति में भी धातु का अवयव का लोप हुआ है। हाँ, पकार रहते यकार का लोप हुआ, हम यकार का लोप हुआ है, तो षष्ठी तत्पुरुष यहाँ पर संघटित हो सकता है ना। लोप हो जाने पर धातु और अवयवस्य लोपे जाते सति आर्ध धातुकम निमित्तीकृत्य गुणवृद्धि न भवतः। सूत्रार्थ यहाँ पर बैठेगा कि नहीं? मिलेगा। हाँ, तो यहाँ दोष होने लग जाएगा। यहाँ पर क्नोपयति का जो गुण इष्ट है वो नहीं होने लगेगा। तो यहाँ चाहिए कि हमें बहुव्रीहि समास करना है, ताकि क्या होगा, अब ये लोप जो है वो आर्ध धातुक का विशेषण बन जाएगा। धातु लोप पद जो है वो आर्ध धातुक का विशेषण बन जाएगा। तो आर्ध धातुक के परे रहता ऐसा आर्ध धातुक जो धातु का अवयव का लोप का निमित्त हो। तो यहाँ पर ऐसा नहीं है, ये जो निच है ये कुछ लोप का निमित्त नहीं बन रहा था। वो प्रत्यय जो है वो इकार, वो लोप का निमित्त नहीं है, लोप का तो पकार निमित्त है। तो बहुव्रीहि आश्रयण करने से क्नोपयति में दोष नहीं आएगा, क्योंकि जो आर्ध धातुक है वो सिर्फ गुण का निमित्तक है, लोप का निमित्तक नहीं है। अच्छा, है ना, केवल गुण ही करवाता है। पकार के आश्रय से लोप किया हमने, लोप जो है वो पकार को आश्रित करके हो रहा था, गुण जो है वो इकार को आश्रय करके आ रहा है। तो अन्य अन्य निमित्त है लोप का और गुण का। हाँ, अब ये आर्ध धातुकम, ये जो आर्ध धातुक जो पद है उसको हम धातु लोपे से विशेषित नहीं करेंगे तो ये दोष आ जाएगा जी, समझ में आया। तो ये विशेष है उसका। न धातु लोप आर्ध धातु के सूत्र में बहुव्रीहि समास का ये पूरा महत्व है। षष्ठी तत्पुरुष से बहुत से सारे सिद्ध हो जाएंगे, जितने भी इष्ट सिद्धि है वो सारे हो जाते हैं, परंतु अनिष्ट प्रसंग में भी क्नोपयति प्रेद्धम इत्यादि जगहों पे भी ये अतिव्याप्ति करने लग जाएगा। इस कारण इसको रोकने के लिए बहुव्रीहि समास का आश्रय किया। धन्यवाद महोदय। धन्यवाद धन्यवाद। अवगतं वा सर्वं? महोदय, मम एकः प्रश्नः अस्ति। अद्यतनपाठस्य न ह्यस्तनवर्गस्य अत्र मरीमृजः इत्यत्र वयं द्वितीयस्य मृद् धातोः वृद्धिः भवति इति भवितुं शक्यते इति दृष्टवन्तः। तत्र परिभाषा पदाङ्गाधिकारे तस्य च तदन्तस्य च इति प्रसक्तिः भवति किल? तत्र तदपि अस्ति। परिभाषा अपि एका वर्तते, प्रकृतिग्रहणे यङ्लुगन्तस्यापि ग्रहणं भवति। प्रकृतिग्रहणे यङ्लुगन्तस्यापि ग्रहणं भवति इति एकः अन्यः नियमोऽपि वर्तते। क्वचित् तदन्तस्य तदन्तस्य च अङ्गाधिकारे तस्य च तदन्तस्य च ग्रहणं भवति इति तु अस्ति एव। तेनैव सह यङ् विषये, यङ्लुगन्तविषये प्रकृतिग्रहणे यङ्लुगन्तस्यापि तस्य ग्रहणम् इति परिभाषा वर्तते। अंगाधिकारात् बहिर्भूतं यत् कार्यं भवति तत्रापि एतद् अंगाधिकारे एव अस्ति किल? अंगाधिकारे अस्ति, तत् सुलभम्। इयं परिभाषा किमर्थम् आरब्धा? यङन्तस्य प्रकृतिग्रहणे यङ्लुगन्तस्यापि ग्रहणम् इति परिभाषा अंगाधिकारात् बहिर्भूतानां कार्याणां विषये आरब्धा। तदुच्यमाना परिभाषा, सा उच्यमाना परिभाषा अत्रापि कार्यं वहति। अत्र उच्यते खलु कोऽयं न्यायः, पर्जन्यवल्लक्षणप्रवृत्तिः। पर्जन्यवल्लक्षणप्रवृत्तिः एवं तत्रापि करोति अत्रापि करोति। अस्तु, अन्यत् पृष्टव्यं किमपि आसीत् वा? अस्तु।
मया तु प्रक्रिया काचित् दत्ता वर्तते, एकवारं पश्यन्तु, तत् प्रेषयामि, तदेकवारं पश्यन्तु। अत्र यङ् उत्पत्तिः कदा भवति, धातुः किं किं स्यात्, किं किं तत्र लक्षणं स्यात् धातोः यदा यङ् प्रत्ययः भवति, यङ् प्रत्यये सति किं किं भवति, अभ्यासकार्याणि किं किं भवन्ति इत्यादि सर्वं तत्र कोष्टकरूपेणापि दत्तं वर्तते। एकवारं प्रेषयामि, तदेकवारम् अवलोकयन्तु सर्वे। आं महोदय। आं महोदय। तत्र तत्सूत्र तत्र प्रकरणं दर्शयामि। अभ्यासप्रकरणं कुत्र अस्ति? सप्तमाध्यायस्य चतुर्थपादस्य अन्ते अन्ते ह्यः दर्शितं गुणो यङ्लुकोः इति सूत्रं। गुणो यङ्लुकोः इति सूत्रादारभ्य तत्सर्वं यङ् यङ्लुगन्तप्रकरणं। तदेकवारं पश्यन्तु। आं महोदय। एकवारं पश्यन्तु।